बोल गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत महापुराण। ओम श्री राधा कृष्णाभ्याम नमः। ओम नमो भगवते वासुदेवाय। अथ चतुर्थो अध्यायः। श्रुत उवाच। अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासा मनोहरः काञ्चीकलापरुचिरो रसन्मुकुटकुण्डलः त्रिभङ्गललितश्चारु कौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिर्मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथाश्रवणार्थं ते गूढरूपेण संस्थिता तदा जय जया रावो रसपुष्टिरलौकिकी चूर्णप्रसूनवृष्टिश्च मुहुः शङ्खरवोऽप्यभूत् तत्सभासंस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत्। अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योऽद्य विलोकितो मया मूढाः शठाः ये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नरलोके ननु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् अघौघविध्वंसकरं तथैव कथासुमानं भुवि नास्ति चान्यत् के विशुद्धयन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः। कुमारा ऊचुः। ये मानवाः पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गाः क्रोधाग्निदग्धाः कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीनाः पितृमातृदूषकाः तृष्णाकुलाश्चाश्रमधर्मवर्जिताः ये दाम्भिका मत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चोग्रपापाश्छलच्छद्मकारिणः क्रूराः पिशाचा एव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति शठाहटेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते तुङ्गभद्रातटे पूर्वं भूतपत्तनमुत्तमं यत्र वर्णाः स्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः श्रौतस्मार्तेषु निष्णातो द्वितीयो भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया धुन्धुली स्मृता
स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तारता क्रूरा प्रायसो बहुजल्पिका सूरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसतोः प्रेम्णा दम्पत्यो रममाणयोः अर्थाः कामस्तयोरासन् सुखाय गृहादिकं पश्चाद्धर्माः समारब्धाः ताभ्यां सन्तानहेतवे गोभूहिरण्यवासांसि दीनेभ्यो यच्छतः सदा धनार्धं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम् एकदा सद्विजो दुःखाद् गृहं त्यक्त्वा वनं गतः मध्याह्ने त्रसितो जातस्तडागं समुपेयिवान् पीत्वा जलं निषण्णस्तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकं नत्वा चापादयोस्तस्य निःश्वसन् संस्थितः पुरः। यतिरुवाच कथं रोदिसि विप्रं त्वं का ते चिन्ता बलीयसी वदं त्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं। ब्राह्मण उवाच किं ब्रवीमिरिसे दुःखं पूर्वपापेन सञ्चितं मदीयाः पूर्वजास्तोऽयं कवोष्णम् उपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या देवा द्विजातयः प्रजा दुःखेन शून्योऽहं प्राणस्त्यक्तुमिहागतः धिग्जीवितं प्रजाहीनं धिग्रहं च प्रजां विना धिग्धनं चानपत्यस्य धिक्कुलं सन्ततिं विना पाल्यते या मया धेनुः सा वन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्ध्यत्वमाश्रयेत् यत्फलं मद्ग्रहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्यान्पत्यस्य किमतो जीवितेन मे इति उक्ता सरुरोधोच्चैः तत्पार्श्वं दुःखपीडितः तदा तस्य यतेश्चित्ते करुणाभूद्गरीयसी तद्भालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यतिः पश्चात् विप्रमुचे सविस्तरम्। यतिरुवाच मुञ्चाज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाद्य त्यज संसारवासनं शृणु विप्रमया तेद्य प्रारब्धं तु विलोकितं सप्तजन्मावधितो पुत्रो नैव च सन्ततेः सगरो दुःखं वापाङ्गपुरा तथा रेमुञ्चाद्य कुटुम्बाशां सन्न्यासे सर्वथा सुखम्। ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत् त्यजाम्यहं प्राणास्
त्वदग्रे शोकमूर्छितः पुत्रादिसुखहीनोऽयं सन्न्यासः शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः चित्रकेतुर्गतः कष्टं विधिलेखविमार्जनात् न यास्यसि सुखं पुत्राद्य यथा देवहतोद्यमः अतो हठेन युक्तोऽसि ह्यर्थिनं किं वदाम्यहम् तस्याग्रहं समालोक्य फलमेकं सदत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दयादानम् एकभक्तं तु भोजनं वर्षाविधि स्त्रिया कार्यं तेन पुत्रोऽति निर्मलः एवमुक्त्वा ययौ योगी विप्रस्तु गृहमागतः पत्न्याः पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटिला तस्य सख्यग्रे चरुरोदः तरुणी कुटिला तस्य सख्यग्रे चरुरोदः अहो चिन्ता ममोत्पन्ना फलं चाहं न भक्षये फलभक्षेण गर्भः स्याद् गर्भेणोदरवृद्धिता स्वल्पभक्षं ततो शक्तिर्गृहकार्यं कथं भवेत् दैवाद् घाटी व्रजेद् ग्रामे पलायेद् गर्भिणी कथं सुखवन्निवसेद् गर्भस्थं कुक्षे कथमुत्सृजेत् तिर्यक्चेदागतो गर्भस्तदा मे मरणं भवेत् प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे मदान्यां मयि सर्वस्वं ननन्दा संहरे तदा सत्यशौचादिनियमो दुराराध्यः सदृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते बन्ध्या वा विधवा नारी सुखिनी चेति मे मतिः एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्या पृष्टं फलं भुक्तं चेति तैरितम् एकदा भगिनी तस्यास्तद्गृहं स्वेच्छया गता तदग्रे कथितं सर्वं चिन्तेयं महती हि मे दुर्बला तेन दुःखेन यनुजे करवाणि किं सा ब्रवीन्मम गर्भोऽस्ति तं दास्यामि प्रसूतितः तावत् कालं सगर्भेव गुप्ता तिष्ठ गृहे सुखं वित्तं त्वं मत्पतेर्यच्छ सते दास्यति बालकं षण्मासिको मृतो बाल इति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलमर्पयेद्धेन्वै त्वं परीक्षार्थं तु साम्प्रतं तत्तदाचरितं सर्वं तथैव स्त्री स्वभावतः अथ कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुन्धुलिं ददौ तया च कथितं भर्त्रे प्रसूतः सुखमर्भकः लोकस्य सुखम् उत्पन्नातं देव प्रचोदयात् लोकस्य सुखम् उत्पन्नम् आत्मदेव प्रचोदयात् ददौ दानं द्विजातेभ्यो जातकर्म विधाय च गीतवादित्र
पितृघोषोऽभूत् तद्द्वारे मङ्गलं बहु। भर्तुरग्रे ब्रवीद्वाक्यं स्तन्यं नास्ति कुचे मम, अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकं। मत्वशुश्च प्रसूताया मृतो बालस्तु वर्तते, तामाकार्य गृहे रक्ष सा तेऽर्हं पोषयिष्यति। पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे, पुत्रस्य धुन्धुकारीति नाम मात्रा प्रतिष्ठितं। त्रिमासे निर्गते चाथ सधेनुः शुशुवेर्भकं, सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं। दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमादधे, मत्वाश्चर्यं जनाः सर्वे दिद्रक्षार्थं समागताः। भाग्योदयोऽधुना जात आत्मदेवस्य पश्यत, धेन्वा बालः प्रसूतस्तु देवरूपीति कौतुकं। न ज्ञातं तद् रहस्यं तु केनापि विधियोगतः, गोकर्णं तं श्रुतं दृष्ट्वा गोकर्णं नाम चाकरोत्। कियत्कालेन तौ जातौ तरुणौ तनया बुभौ, गोकर्णः पण्डितो ज्ञानी धुन्धुकारी महाखलः। स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः, दुष्परिग्रहकर्ता च स्वहस्तेन भोजनं। चौरः सर्वजनद्वेषी परवेश्म प्रदीपिकः, लालनायार्भकान् धृत्वा सद्यः कूपे न्यपातयत्। हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः, चाण्डालाभिरतो नित्यं पाशहस्तः स्वसङ्गतः। तेन वेश्याकुसङ्गेन पितृं वित्तं तु नाशितं, एकदा पितरौ ताडय पात्राणि स्वयमाहरत्। तत्पिता कृपणः प्रोच्चैर्धनहीनो रुरोधः, वन्ध्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः। क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत्, प्राणास्त्यजामि दुःखेन ह्यकष्टं मम संस्थितं। तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः, बोधयामास जनकं वैराग्यं परिदर्शयन्। असारः खलु संसारो दुःखरूपी विमोहकः, सुतः कस्य धनं कस्य स्नेहावान् ज्वलते निशम्। न चेन्द्रस्य सुखं किञ्चिन्न सुखं चक्रवर्तिनः, सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः। मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गतिः, निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज। तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत्, किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम्। अन्धकूपे स्नेहपाशे बद्धः सन् गुरहंसठः, बद्धः पङ्गुरहंसठः, कर्मणा पतितो नूनं मामुद्धर दयानिधे। गोकर्ण उवाच
देहे स्थिमासुरुधिरे अभिमतिं त्यज त्वं जायासुतादिषु सदा ममतां विमुञ्च पश्यानिशं जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भवभक्तिनिष्ठः धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधु पुरुषान् जहि कामतृष्णाम् अन्यस्य दोषगुणचिन्तन मासु मुक्त्वा सेवाकथारसमहो नितरां पिउ त्वम् एवं सुतोक्तिवसतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गत षष्टिवर्षः युक्तो हरेरनुदिनं परिचर्ययासौ श्रीकृष्णमापनियतं दशमस्य पाठात्। इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये विप्रमोक्षो नाम चतुर्थो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। सुखदेव जी महाराज की जय। अथ पंचमो अध्यायः। श्रुत उवाच पितर्युपरते तेन जननी ताडिता भृशं क्व वित्तं तिष्ठति ब्रूहि हनिष्ये लत्तया न चेत् इति तद्वाक्यसन्त्रासास् जनन्या पुत्रदुःखतः कूपे पातः कृतो रात्रौ तेन सा निधनं गता। गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः धुन्धुकारी गृहे तिष्ठत् पञ्चपण्यवधूव्रतः अत्युग्रकर्मकर्ता च तत्पोषण विमूढधीः एकदा कुलटास्तास्तु भूषणान्यभिलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन् यतस्ततश्च संहृत्य वित्तं भीष्म पुनर्गतः ताभ्योऽयच्छत् सुवस्त्राणि भूषणानि कियन्ति च बहुवित्तचयं दृष्ट्वा रात्रौ नार्यौ व्यचारयन् चौर्यं करोत्यसौ नित्यम् अतो राजा गृहीष्यति वित्तं हृत्वा पुनश्चैनं मारयिष्यति निश्चितम् अतोऽर्थगुप्तये गूढम् अस्माभिः किं न हन्यते निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित् इति ता निश्चयं कृत्वा सुप्तं सम्बद्ध्य रश्मिभिः पाशं कण्ठे निधायास्ये तन्मृत्युमुपचक्रमुः त्वरितं न ममारासौ चिन्तायुक्तास्तदाभवन् तप्ताङ्गारसमूहाश्च तन्मुखे हि विचिक्षिपुः अग्निज्वालातिदुःखेन व्याकुलो निधनं गतः तं देहं मुमुचुर्गते प्रायः साहसिकाः स्त्रियः न ज्ञातं तद्रहस्यं तु केनेपीदं तथैव च लोकैः पृष्टा वदन्ति स्म दूरं यातः प्रियो हि नः आगमिष्यति वर्षेऽस्मिन् वित्तलोभविकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेद्बुधः विश्वासे यः स्थितो मूढः स दुःखैः परिभूयते सुधामयं वचो यासां कामिनां रसवर्धनं हृदयं क्षुरधाराभं प्रियः को नाम योषितां संहृत्य वित्तं तायाताः कुल्टा बहुभर्तृकाः
धुन्धुकारी बभूवाथ महान् प्रेतः कुकर्मतः वात्यारूपधरो नित्यं धावन् दश दिशोऽन्तरं शीतातपपरिक्लिष्टो निराहारः पिपासितः न लेभे शरणं क्वापि हा दैवेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकाद्बुध्यत अनाथं ते विदित्वैव गया श्राद्धं चीकरत् यस्मिंस्तीर्थे तुषयाति तत्र श्राद्धं वर्तयत् एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयिवान् रात्रौ ग्रहाङ्गणे स्वप्तुम् आगतो लक्षितः परैः तत्र सुप्तं सविज्ञाय धुन्धुकारी स्वबान्धवं निशीथे दर्शयामास महारौद्रतरं वपुः सकृन्मे सह सक्रद्धस्थे सकृच्च महिषो भवत् सक्रदिन्द्रः सकृच्चाग्निः पुनश्च पुरुषो भवत् वैपरीत्यमिदं दृष्ट्वा गोकर्णौ धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चित्याथ तमब्रवीत्। गोकर्ण उवाच कस्त्वम् उग्रतरो रात्रौ कुतो यातो दशामिमां किं वा प्रेतः पिशाचो वा राक्षसोऽसीति संशयः। सूत उवाच एवं पृष्टस्तदा तेन रुरोदोच्चैः पुनः पुनः अशक्तो वचनोच्चारे संज्ञामात्रं चकारः ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तम् उदैरयत् तत्सेक हतपापोऽसौ प्रवक्तुम् उपचक्रमे। प्रेतोवाच अहं भ्राता त्वदीयोऽस्मि धुन्धुकारीति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नासितं मया कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकः सोऽहं स्त्रीभिर्दुःखेन मारितः अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहं वाताहारेण जीवामि दैवाधीनफलोदयात् अहो बन्धो कृपा सिन्धो भ्रातर्मामासु मोचय। गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमथाब्रवीत्। गोकर्ण उवाच त्वदर्थं तु गया पिण्डो मया दत्तौ विधानतः तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत् गया श्राद्धन्न मुक्तिश्चेत् उपायो न परस्त्विह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरम्। प्रेत उवाच गया श्राद्ध सतेनापि मुक्तिर्मे न भविष्यति उपायम् अपरं कञ्चित् त्वं विचारय साम्प्रतम् इति तद्वाक्यम् आकर्णे गोकर्णो विस्मयं गतः सतश्राद्धैर्न मुक्तिश्चेत् साध्यं मोचनं तौ इदानीं तु निजं स्थानम् आतिष्ठ प्रेत निर्भयः त्वन्मुक्तिसाधकं किञ्चिद् चरिष्ये विचार्य च धुन्धुकारी निजस्थानं तेनादिष्टस्ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं न तदध्यगात् प्रातस्तमागतं दृष्ट्वा लोकाः प्रीत्या समागताः तत्सर्वं कथितं तेन यज्ञातं च यथा निशे विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः
मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान्। ततः सर्वैः सूर्यवाक्यं तन्मुक्तौ स्थापितं परं। गोकर्णः स्तम्भनं चक्रे सूर्यवेगस्य वै तदा। तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकं। तच्छ्रुत्वा दूरतः सूर्यः स्फुटमित्यभ्यभाषत। श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु इति सूर्यवचः सर्वैर्धर्मरूपं तु विश्रुतं। सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्वदिं। गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः। तत्र संश्रवणार्थाय देशग्रामाज्जनाययुः संबन्धवृद्धमन्दाश्च तेऽपि पापक्षयाय वै। समाजस्तु महान् जातो देवविस्मयकारकः। यदैवासनमास्थाय गोकर्णो कथयत् कथाम्। सप्रेतोऽपि तदा यातः स्थानं पश्यन्नितस्ततः। सप्तग्रन्थियुतं तत्रापश्यत् कीचकमुच्छ्रितं। तन्मूलच्छिद्रमाविश्य श्रवणार्थं स्थितो ह्यशो। वातरूपी स्थितिं कर्तुमशक्तो वंशमाविशत्। वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः। प्रथमस्कन्धतः स्पष्टम् आख्यानं धेनुजोऽकरोत्। दिनान्ते रक्षिता गाथा तदा चित्रं बभूवः। वंशैकग्रन्थिभेदोऽभूत् शब्दं पश्यतां सतां। द्वितीये तथा सायं द्वितीये ग्रन्थिभेदनं। तृतीये तथा सायं तृतीये ग्रन्थिभेदनम्। एवं सप्तदिनेश्चैव सप्तग्रन्थिविभेदनं कृत्वा सद्वादशस्कन्ध श्रवणात् प्रेततां जहौ। दिव्यरूपधरो जातस् तुलसीदाममण्डितः। पीतवासा घनश्यामो मुकुटिकुण्डलान्वितः। ननां भ्रातरं सद्यो गोकर्णमिति चाब्रवीत्। त्वयाहं मोचितो बन्धो कृपया प्रेतकश्मलात्। धन्या भागवती वार्ता प्रेतपीडाविनाशिनी। सप्ताहोऽपि तथा धन्यः कृष्णलोकफलप्रदः। कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते। अस्माकं प्रलयं सद्यः कथा चेयं करिष्यति। आर्द्रं शुष्कं लघु स्थूलं वाङ्मनः कर्मभिकृतं। श्रवणं विदहेत् पापं पावकः समिधो यथा। अस्मिन् वै भारते वर्षे सूर्यभिर्देव संसदि। अकथाश्राविणां पुंसां निष्फलं जन्म कीर्तितं। किं मोहतो रक्षितेन सुपुष्टेन बलीयसा। अध्रुवेण शरीरेण सुखशास्त्रकथां विना। अस्थिस्तम्भं स्नायुबद्धं मांसशोणितलेपितं। चर्मावनद्धं दुर्गन्धं पात्रं मूत्रपुरीशयोः। जराशोकविपाकार्तं
जराशोकविपाकार्तं रोगमन्दिरमातुरं दुष्पूरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं भस्मसंज्ञान्तं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतोऽयं साधयेन्नहि यत्प्रातः संस्कृतं चान्नं सायं तच्च विनश्यति तदीयरससम्पुष्टे काये का नाम नित्यता सप्ताहश्रवणाल्लोके प्राप्यते निकटे हरिः अतो दोषनिवृत्त्यर्थम् एतदेव हि साधनं बुद्बुदा इव तोयेषु मशका इव जन्तुषु जायन्ते मरणायैव कथाश्रवणवर्जिताः जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्रं किमु तदा चित्तग्रन्थिभेदः कथाश्रवात् भिद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि सप्ताहश्रवणे कृते संसारकर्दमालेप प्रक्षालनपटीयसी कथातीर्थे स्थिते चित्ते मुक्तिरेव बुधैः स्मृता एवं ब्रुवति वै तस्मिन् विमानमागमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरद्दीप्तिमण्डलं सर्वेषां पश्यतां भेजे विमानं धुन्धुलिसुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्ण उवाच अत्रैव बहवः सन्ति श्रोतारौ मम निर्मलाः आनीतानि विमानानि न तेषां युगपत् कुतः श्रवणं समभागेन सर्वेषामिह दृश्यते फलभेदः कुतो जातः प्रब्रुवन्तु हरिप्रियः हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वैर्न तथा मननं कृतं फलभेदस्ततो जातो भजनादपि मानद सप्तरात्रमुपोष्यैव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्थिरचित्ते कृतं भृशम् अदृढं च हतं ज्ञानं प्रमादेन हतं श्रुतं संदिग्धो हि हतो मन्त्रो व्यग्रचित्तो हतो जपः अवैष्णवो हतो देशो हतं श्राद्धं पात्रकं हतं श्रोत्रिये दानम् अनाचारं हतं कुलं विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषजयश्चैव कथायां निश्चला मतिः एवमादिकृतं चेत् स्यात् तदा वै श्रवणे फलम् पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसतिर्ध्रुवं गोकर्णतौ गोविन्दो गोलोकं दास्यति स्वयम् एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तनाः श्रावणे मासि गोकर्णः कथामुचे तथा पुनः रात्रवतीं भूयः श्रवणं तैः कृतं पुनः कथा समाप्तौ यज्जातं श्रूयतां तच्च नारद विमानैः सह भक्तैश्च हरिराविर्बभूवः जय शब्दा नमः शब्दास्तत्रासन् बहवस्तदा पाञ्चजन्यध्वनिं
चक्रे हर्षात् तत्र स्वयं हरिः गोकर्णं तु समालिङ्ग्य करोत्स्व सदृशं हरिः श्रोतृन्नन्यान् घनश्यामान् पीतकौसेयवाससः किरीटिनः कुण्डलिनस्तथा चक्रे हरिः क्षणात् किरीटिनः कुण्डलिनस्तथा चक्रे हरिः क्षणात् तद्ग्रामे ये स्थिता जीवा आसु चाण्डालजातयः विमाने स्थापितास्तेऽपि गोकर्णकृपया तदा प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालो गोलोकं गोपवल्लभं कथाश्रवणतः प्रीतो निर्ययौ भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण संगताः तथा कृष्णेन ते नीता गोलोकं योगिदुर्लभं यत्र सूर्यस्य सोमस्य सिद्धानां न गतिः कदा तं लोकं हि गतास्ते तु श्रीमद्भागवत श्रवात् ब्रूमोऽत्र ते किं फलवृन्दमुज्ज्वलम् ब्रूमोऽत्र ते किं फलवृन्दमुज्ज्वलम्। एक श्लोक फिर से पढ़ देते हैं। यत्र सूर्यस्य सोमस्य सिद्धानां न गतिः कदा तं लोकं हि गतास्ते तु श्रीमद्भागवत श्रवात् ब्रूमोऽत्र ते किं फलवृन्दमुज्ज्वलं सप्ताहयज्ञेन कथासु सञ्चितं कर्णेन गोकर्णकथाक्षरो यैः पीतश्चिते गर्भगता न भूयः वाताम्बुपर्णासन्देहशोषणैः तपोभिरुग्रैश्चिरकालसञ्चितैः योगैश्च संयाति न तां गतिं वै सप्ताहगाथाश्रवणेन यान्ति यम् इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानन्दपरिप्लुतः आख्यानमेतत् परमं पवित्रं श्रुतं सकृद्वैविदहे दघौघं श्राद्धे प्रयुक्तं पितृतृप्तिमावहेन् नित्यं सुपाठाद् पुनर्भवं च इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये गोकर्ण मोक्ष वर्णनम नाम पंचमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। तदीयं वस्तु गोविंदम तुभ्यमेव समर्पयेत्। बोलो सुखदेव जी महाराज की जय, व्यास जी महाराज की जय, अपने गुरु माता पिता की जय। जय जय श्री सीताराम, जय जय श्री राधे, हर हर महादेव।